निष्क्रांतस्य बुभुक्षया पुष्कर पत्र पतित जल बिंदुरिव चंचलायते उपेवक्षे यावत् गृहं गत्वा जानामि यत् भोजनस्य व्यवस्था पिहिता नमः एतद् अस्माकं गृहं यावत् प्रविशामि यथा लौही परिवर्तन काल तारा भूमि स्नेहोद्भावन सुगंध इव गंध उत्सव इव परिभ्रमन परिवश्यक जना किन्नु भोजनस्य व्यवस्था विहिता नवा यावत् आर्याम शब्दापया आर्ये आर्ये इतस्तावत् आर्ये किन्तु अस्माकं गृहे कोऽपि प्रातराशः अस्ति अस्ति चिरञ्जीव एवं शोभनानि भोजनानि दात्री भव आर्य त्वामेव प्रतिपालयन्ति तिष्ठामि आर्ये किन्तु कमपि सुस्वादु वस्तु अस्ति अस्ति देवास्त्वाम् आश्वासयन्तु आर्ये किं किम् अस्ति घृतं गुडो दधि तण्डुलाश्च सर्वमस्ति आर्ये एतत् सर्वम् अस्माकं गृहे अस्ति नहीं नहीं अन्तरापणे अनादि सर्वं ते आशाच्छिद्यताम् अभावं च गमिष्यसि अहं तु चण्डप्रवातो क्षिप्त तृणसमूह इव पर्वतात् दूरमारोप्य पातितः मा बिभिः मुहूर्तकं प्रतिपालयतु आर्य सर्वं सज्जं भविष्यति लब्धं नाम एतत् अद्य मम उपवासस्य आर्य सहायो भवतु आर्ये किं नामधेय आर्यायाः उपवासः अभिरूपपतिर्नाम पश्यन्तु भवन्तः मम किं भविष्यति अथवा अन्यस्मिन् जन्मे इयं पतिं वाञ्छति स्पष्टं पृच्छामि आर्ये अस्मिन्नेव जन्मनि जन्मान्तरे वा जन्मान्तरे सर्वं तावत् तिष्ठतु ननु कोनु आर्यायाः उपवासस्य उपदेशिकः अनेन वरिवस्यकेन चूर्णगोष्ठ साधु चूर्णगोष्ठ साधु यदि आर्यस्य अनुग्रह तदेच्छेयम् अस्मादृश जनयोग्यं कञ्चित् ब्राह्मणं निमन्त्रयतु धर्मिष्ठा खलु नियोगः तेन प्रातराशोऽपि मे भविष्यति आर्या यद्येवं तर्हि प्रविशतु तत्र भवति अहमपि अस्मादृशजनयोग्यं कञ्चित् दरिद्र ब्राह्मणम् अन्वेषे यदारे आज्ञापय कुत्र नु खलु दरिद्र ब्राह्मणम् अन्वेषे
अत्र तु सर्वे एव धनिनः सन्ति। अस्तु अन्विषामि। अये अयम् आर्यचारुदत्तस्य वयस्य आर्यमैत्रेयो नाम दरिद्रब्राह्मण इति एव आगच्छति। यावत् उपनिमन्त्रयामि। भो आर्य निमन्त्रितोऽसि। मां निर्धनं मत्वा आमन्त्रणस्य तिरस्कारः न कार्यः। सम्पन्नमशनं भविष्यति। घृतं गुडो दधि तण्डुलाश्च सर्वं मिलिष्यति। अपि च दक्षिणामाशका भविष्यन्ति। अरे अन्यमन्यं निमन्त्रयतु तावत्। घृत गुण दधि सुसमृद्धो धूपित सूपोपदंश संभिन्नम् सत्कार दत्तमिष्टम् भुज्यताम् भक्तमार्येण। भो आर्य भो आर्य। अरे अन्यमन्यं निमन्त्रयतु। अरिक्तकः तावदहम्। अरे भणामि अरिक्तकः तावदहम्। किं भणसि? संपन्न अशनम अशितव्यं भविष्यति इति। अरे पुनर्जानामि अधिक मधुरस्य आम्रस्य अयोग्यतया अस्थि न भक्षयत इति। किं वाम इदानीं उल्लाल्य उल्लाल्य भणसि? भणामि व्यापृत इति। किं भणसि? दक्षिणा माशकापि भविष्यन्ति इति। एष वाचा प्रत्याख्यातो हृदयेन अनुवध्यमानो गम्यते। अहो अत्याहितम्। अहमपि नाम मैत्रेयः परस्य आमन्त्राणि इति तर्कयामि। तत्र भवतः चारुदत्तस्य गेहे अहोरात्रं नानाविधैः सिद्धैः हिङ्गुविद्धैः समुद्गारसुगन्धिभिः आकण्ठमात्रम् असित्वा चत्वरवृषभ इव मूलककथाद्यैः दिवसं क्षिपामि। स एव इदानीमहं तस्य दरिद्रतया समं पारावतैः साधारणवृत्तिमुपजीवन् इतस्ततः परिभ्रमन् तस्य आवासम् एव गच्छामि। अन्यच्च आश्चर्यं मम उदरम् अवस्थाविशेषं जानाति। अल्पेनापि तुष्यति बहुकमपि भरं ओदनभरणं भविष्यति। दीयमानं न याचते अधीयमानं हा न च प्रत्याचष्टे। किं न खलु अहम् ईदृशेन न सन्तुष्टः। तत् षष्ठीकृतदेवकार्यस्य आर्यचारुदत्तस्य कारणात् गृहीतानि सुमनसः अन्तरीयवासस्य यावत् पार्श्वपरिवर्ति भवान् यावत् येनम् उपसर्पामि। गृहदेहलीनां हंसैश्च सारसगणैश्च विलुप्तपूर्वः तास्वेव सम्प्रति विरूढतृणाङ्कुरासु बीजाञ्जलिः पतति कीटमुखावलीढ। भो अलमिदानीं भवान् अतिमात्रं सन्तप्तुं। पुरुषयौवनानि इव गृहयौवनानि अपि दशाविशेषम् अनुभवन् आसमुद्रसारदानविपन्नविभवस्य बहुलपक्षचन्द्रस्य ज्योत्स्ना परीक्षय एव भवतः रमणीयोऽयं दरिद्रभावः। वयस्य नाहं नष्टां श्रियम् अनुशोचामि।
रसज्ञस्य तु पुरुषस्य व्यसनं दारुणतरं मां प्रतिभाति कुतः सुखं हि दुःखान्यनुभूय शोभते यथान्धकारादिवदीपदर्शनं सुखात् तु यो याति दशां दरिद्रतां स्थितः शरीरेण मृतश्च जीवति समुद्रपत्तन सारभूतः तादृशः अर्थसञ्चयः क्व गतः वयस्य यत्र गतानि मे भागधेयानि क्षीणा ममार्था प्रणयी क्रियासु विमानितं नैव परं स्मरामि एतत्तु मे प्रत्यय दत्त मूल्यं सत्वं सखे न क्षयमभ्युपैति वयस्य किं भवान् अर्थविभवं चिन्तयति सत्यं न मे धन विनाश गता विचिन्ता भाग्य क्रमेण हि धनानि पुनर्भवन्ति एतत्तु मां दहति नष्ट धनश्रियो मे यत् सहृदात् सुजने शिथिली भवन्ति एते इदानीं दास्याः पुत्राः अर्थव्यापाराः गोपालधारका इव मशकभीताः गृहात् निरगच्छन्ति धनविनाशदुःखस्य परश्चिन्त्यमानस्य वसन्ते वृद्धस्य शरस्तम्भः शरस्तम्भस्य एव अङ्कुरा अङ्कुरा उद्भ्रमन्ति तद् भवतः अलं परिसन्तापेन किमर्थं सन्तापं करिष्ये किञ्च अहं दरिद्रः यस्य मम विभवानुवशा भार्या समदुःखसुखो भवान् सत्त्वं च न परिभ्रष्टं यत् दरिद्रेषु दुर्लभम् किं वासुदेवः तव पत्तने सह कुञ्च
जन समक्षम काममेतन्नवाच्यम विपणिषु हतशेषाः रक्षिणः साक्षिणो मे। अहम् इदानीं सज्जयिता संवृत्ता साधुगुणान् स्वयमेव मन्त्रये कथमिति अकार्यं न करिष्यति। वसञ्च सेड्ये सुष्ठु भावो भणति बहुमान्यते खलु तावत् बलवज्जन दुर्लभो नन्या वस्यवासु अलं तस्मात् दृश्यकाङ्गोसहित्वा व्योम्रतः खलु भवति न नाम जीवति। आर्य कुलपुत्र जलस्य शील परितोषोपजीवनी गणिका खल्वः अतः खलु प्रार्थ्यते। आर्य अस्मात् जनात् किमिष्यते शरीरं वा अथवा अलङ्कारो वा। न पुष्पमोक्षणम् अर्हति लता कृतम् अलङ्कारेण। इदानीमहम् आत्मानं न सन्तापयेयम्। भावो एषा अन्धकारपूरित गभीररथ्या दृश्यते मा खलु अत्र भ्रंशयितव्या। आह कामदेवानुयाता नयन प्रभृति संस्थूलं मात्र दरिद्रो सार्थवाह वटुकं चारुदत्तं कामयत एषा। भावो इदं तस्य गृहस्य पक्षद्वारं किम्? एतत् तस्य गेहं दृष्ट्यादानि अमित्रजन निरोधेन प्रियजन समीपम् उपनीतास्मि भवतु एवं तावत् करिष्यामि। भावो नष्टा ज्ञाता नष्टा कथं नष्टा अन्विष्यताम् अन्विष्यताम् भावो न दृश्यते न दृश्यते भावो न दृश्यते। अन्त वञ्चिता स्मः वसन्ति सेने उपलब्धा इदानीमसि कामं प्रदोषति मिरेण न दृश्यसे त्वं सौदामनीं जलदो दर्शन्निरुद्धा त्वां सूचयिष्यति हि वायु पशोपनीतो गन्धश्च शब्दमुखराणि च भूषणानि। भावो वयस्य एकाकी अहं कथं गमिष्यामि। एवम् अस्तु। रदनिके रदनिके
आगच्छ भट्टीदारको यमस्मि अनुगच्छ अत्र भवन्तम् यत् भर्ता अज्ञापयति आर्यमैत्रेय चलतु भवति राधानिके दीपम् अहं नेष्यामि अस्तु यथा भवान् मन्यते तथा अस्तु राधानिके अपाप भ्रमपक्ष द्वारम् कार्यम्
परिजनैः मां शब्दावयति भवतु रक्षितासि मारुताभिलाषि प्रदोषः तद् गृह्यतां प्रवारकमिदम् अनुदासीनं यौवनमस्य पट्वास्कन्धः सूचयति तदनिके प्रविशताम् अभ्यन्तर्चतुश्शालम् अभागिनी अहम् अभ्यन्तर्प्रवेशस्य इदानीं न प्रविशसि इदानीं अहं किं करिष्यामि रदनिके किं विलम्बसे भर्तृदारिको अहं तुल्यमस्मि इयमिदानीं का अविज्ञातप्रयुक्तेन धर्षिता ममवाससा संवृता शरदभ्रेण चन्द्रलेखेव शोभते नाटकस्त्री गणिका दारिका अस्माकं देहं प्रविष्टा या भवता अलंकारेण शास्त्रो निर्यातयितव्या अयं प्राप्त कालः अहं बलात्कारे नियमाने इति ननु भणति इदानीम् आरे शरणागतास्मि न भेतव्यं न भेतव्यं किं वसन्तसेना एव एषा वयस्य वसन्तसेना खलु इयं या भवता कामदेवानुयान प्रभृति नयनमात्रे मनोभावेन हृदयेन उदुह्यते वयस्य पश्यतु इमां भवान् आम् पश्यामि एनां यत्र मे पतितः कामः क्षीणे विभवसञ्चये रोषः कुपुरुषस्यैव स्वाङ्गेष्विवावसीदति अदत्तभूमि प्रवेशप्रदर्शनेन अपराधाहम् आर्यं शीर्षेण प्रसादयामि यदि एवम् अहमपि तावत् वेश्यसमुदाचारेण सापराधः भवतीं प्रसादयामि अहो विवन्दितौ इव शकटिकां दुर्विनीतवलिवर्तौ अन्योन्यं संक्लेशयतः भवतु इदानीम् अहं कं प्रसादयामि भवतु रदनिकां प्रसादयामि रदनिके प्रसीदतु प्रसीदतु भवति भवती परवान् अस्मि किम् अनुतिष्ठति स्नेह मधुरं खल्वेष्टव्यम् अदक्षिणं खलु प्रथम दर्शने यदृच्छा गतया इह वस्तु तदेवं करिष्यामि यदि मे आर्यः प्रसन्नः तया मे अलङ्कारः इहैव स्थास्यति तदिव अलङ्कार निमित्तं पापा माम् अनुसरन्ति अहमपि आर्येण रक्षिता गृहं गन्तुम् इच्छामि अन्वर्थम् उपदिशति मैत्रेय गृह्यता नमे श्रद्धा मूर्ख गृह्यतां यत् भवान् अज्ञापयति नयतु नयतु भवति रदनिके रदनिके षष्ठ्यां सप्तम्यां च धारय अहम् अनध्यासे अष्टम्यां धारयिष्यामि भवतु गृहाणेतत् शास्त्रं व्याचक्ष्मानस्य भर्तृपुत्रस्य तदानीम् अवसरो भवति तद् आनयतु गृहाणेत मैत्रेय अनुगच्छ अत्र भवतीं वयस्य क्वैव कलहंसिनि कः अहं काकराजः चारुदत्त भवान् एव अत्र शोभते भवतु नाम दीपिका तावत् भो भोः गणिका इव दीपिका अपि निस्नेहा संवृत्ता कृतं दीपिकया उदितः खलु भगवान् सर्वजनसामान्यप्रदीपश्चन्द्रः भवती राजमार्गेण निष्क्रमणः क्रियताम्
त्वद्विना दृश्यते मद्भवे रिक्तता अंगा